ఓం శ్రీ దక్షిణామూర్తయ్యే నమ ఎన్నో జన్మాల పుణ్యఫలం ఉంటేనే గాని ఈ స్తోత్రం వినలేరు గురు అనుగ్రహం పొందాలంటే ఈ స్తోత్రం విన్నా చదివినా స్వామి అనుగ్రహం తప్పకుండా లభిస్తుంది దక్షిణామూర్తి స్వామివారి చిత్రపటమును ఐదు నిమిషాలు చూసినా చాలు మనకు తెలియని అనుభూతిని పొందవచ్చు చిన్నపిల్లలకు స్వామి చిత్రపటం చూపించి ధ్యానిస్తే జ్ఞానం సిద్ధిస్తుంది మరియు అన్నింట విజయం సాధిస్తారు అటువంటి ఈ స్తోత్రాన్ని భక్తి శ్రద్ధలతో పటిస్తే ఫలితం చెప్పతరమా ఓ पश्यन्नात्मनि मायया बहिरिवोद्भूतं यता निया यः साक्षात् कुरुते स्वात्मानमेव द्वयम् तस्मै श्रीगुरु तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः माया कल्पितदेशकालकलनवैचित्र्यचित्रीकृतम् मायावीव विशृम्भयेत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पादकं वासते साक्षात्तमसीदिवेदवचसा यो बोधयत्याश्रितान् यस्साक्षात्करुणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधो तस्मै श्रीगुरुमूर्तयेदं श्रीदक्षिणा तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये नानाछिद्रघटोदरस्थितामहादीपप्रभास्वरम् ज्ञानं यस्य तु बहिः स्पन्दते जानामीति तमेव पान्तमनुभात्ये तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तयेतये तस्मै श्रीगुरुमूर्तये न मैदं श्रीदक्षिणामूतये देहं प्राणमपिन्द्रियण्यपि चलम् बुद्धिम् च शून्यम् विदुः स्त्रीबालान्दजडोपमास्वहमिति वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूतये न म इदम् तस्मै श्रीगुरुमूर्तये नम इदं इदम् श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमच्छदनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषुप्त पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्याभिज्ञायते श्री गुरु तस्मै श्री <borrowing> श्री श्रीगुरुमूर्तये न इदं <GDP> श्रीदक्षिणा बाल्यादिष्वपि जाग्रदादिषु तथा सर्वस्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यं तस्पुरं तं सदा

शिष्याचार्यतया तथैव पितृपुत्राध्यात्मनावेदतः स्वप्ने जागृतिमाया एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरु तस्मै श्रीगुरुमूर्तये न मयिदं ऊरम्बांसनलो निलोम्बरमहर्नदो हिमांशुः पुमान् इत्याभादिचराचरात्मकमिदम् यस्यैव मूत्याष्टकम् नान्यात् किञ्चन विद्यति विमृशताम् यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये नमैदं श्रीदक्षिणामूर्तये गुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये सर्वा तत्त्वमिति स्फुटीकृतमिदम् यस्मादमुष्पिंस्तवे तेन स्वश्रवणात् तदर्थमनना च सङ्कीर्तनात् सर्वा तत्त्वमहाविभूतिसहितम् चादिश्वरत्वम् स्वतः सीत्येतत्पुरुनष्टदा परिणतं चैश्वर्येतत्पुरुनष्टदा परिणतं चैश्वर्यमव्याहतम् इति श्रीशङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्